ये सुण्त आमंत्रो वातपतिश्रोतस्तुं ते बना अहमे सर वना दुष्ट देवे धृतमिगामीरंगण वीरम गम आम शम सौ वेद अहम गुम्खा तदों मेंशेपय हम तबाह अहंजलाय सम पड़ोम्य हम जाह सो वेद ममजो निस्वात्म

यच्चिच्च कत्सर्वं दृश्यते तत्सर्वं ज्ञापनारागणस्थिनः अनन्तमव्यं तडिकं समुत्पेकं विश्वशम्भुवं पद्मकोशात् पी पार्श्वहृदयाञ्चाप्योद अधो निष्ठापितस्याधैराभ्यामुपुरितिष्ठति ज्वारवाराकुलम्भाभिः विश्वस्यावितरं महत् दन्ततकं शराविस्वरं हत्याकोशसन्धिमम्

ओम सह نقا سوچا اوم تبرمان اوم تکادور اوم تاتمان اوم تات ستم اوم تات سربم بھاوا

हे एवं वेन यो पामाय तनं वेन आयतनपाङ्गवते असोकैतपन्नपामायदहम् आयतनपाङ्गवते यो आयतनं वेन आयतन पराङ्गवती आहोकैयामुश्रतपद आयदहम् आयतन पराङ्गवते हे एवं वेन यो पामायतनं वेन आयतन पराङ्गवते चन्द्रमाता पामायदहम् यश्चन्द्रमस आयतनं ै सन्दमस आय तथम् आयतनपान्धवते एवं वेदा यो पामायम् तेन आयतनपान्धवते नक्षत्राणि वा पावायुम् आयतनपान्धवते यो नक्षत्राणावा स्यागदरं भेन आयतनवान्धवते या ओवैवञ्चनस्य विदधं आयतनवान्धवते दैवं वेदा जोपामानितनभेना आयतनवान्धवते सम्मतसरोभापामानितहं आयतनवान्धवते सम्मतरस्याविदनमभेना आयतनवान्धवते या ओवै सम्मतरस्याविदनमं आयतनवान्धवते दैवं वेदा जोसनाहम मृदस्थ

சீவந்த தன்மஸ்ரீராமச்சோய ஆஞ்சலேஜா வித்மெ மகாபலேவீ தந்தோஹனுமான் பிரச்சோய அது வஜ் கால வித்மேஷ்டமஸேவீ நந்தோ நாரசிம்ம பிரச்சோய அக வேதாத்மராஜவித்ரஹே ஹரர்வீ தந்தோம பிரச்சோயைதலவித்மாலீராஜதேவீ தந்தோ அக் பிரச்சோதையாஸ்க देवहि अन्नपोणा सर्वसिन्न काम प्रचोदयाथ पाक्या कन्याकुमारेवि कन्नो प्रचोदयाजन सर्पनादाय सुब्रह्मण्य स्वामी प्रचोदया भूतनाथावत्ता शास्त्र प्रचोदयाद हरिहरभस्ताय देवहि वादेविध अय्यपस्वामी प्रचोदया

ब्रह्मपुरादि सुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मदुःखविनाशनलिङ्गं तत्प्रणमानि सदाशिवलिङ्गं देवमुभरार्चितलिङ्गं कामदहनकरुणाकरलिङ्गं रावणतत्पविनाशनलिङ्गं तत्प्रणमानि सदाशिवलिङ्गम् सर्वसुगन्धसुरेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणहावि सदाशिहरिङ्गं कनकमहामणिभूषितलिङ्गं हणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञाशनलिङ्गं तत्प्रणहावि सदाशिहलिङ्गम् कुङ्कुमचन्दनरेपितलिङ्गम् अङ्गजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्रणमामि सदाशिवलिङ्गं देवगणार्चितदेवितलिङ्गम् आवैभक्तिरेव च लिङ्गं हिनकरकोटिप्रभाकरलिङ्गं तत्रणमामि सदाशिवलिङ्गम् लिङ्गम् हस्तदरिद्रविराशनलिङ्गं तत्प्रणवामि सदाशिवलिङ्गं सुरगुरु सुरवरपूजितलिङ्गं सुरवरपुष्पसदाक्षितलिङ्गं परातरं परमात्मकलिङ्गं तत्प्रणवामि सदाशिवलिङ्गं ब्रह्मबुरारि सुराक्षितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्म च दुःखविराशनलिङ्गं तत्प्रणवामि सदाशिवलिङ्गम्